नमस्काराः सुधीयः सिद्धान्तकौमुद्याः द्वादिप्रकरणे अद्य 59-अधिकशततमः पाठः प्रारभ्यते। विगते पाठे ग्लासनावनुवमां च इति गणसूत्रपर्यन्तं व्याख्यातम्। तस्य प्रत्येकं धातोः ण्यन्तस्य उदाहरणम् अपि प्रदत्तम्। ग्लपयति ग्लापयति इत्यादि उपसर्गरहितानां येषां विकल्पेन भवति मित्वम्। ततः अग्रे अद्य न कम्यमि च माम् इत्यारभ्य कानिचित् सूत्राणि व्याख्यातव्यानि उदाहरणानि च देयानि। तत्र न कम्यमि च माम् इति सूत्रे पदद्वयं वर्तते। न इति अव्ययम्, कम्यमि च माम् इति षष्ठी बहुवचनान्तम्। तत्र कमिश्च अमिश्च चम च इति एतेषां त्रयाणां द्वन्द्वः वर्तते। कम्यमि चमः प्रथमा बहुवचने, तस्य षष्ठी बहुवचने कम्यमि चमाम्। अनेन सूत्रेण मित्वस्य निषेधो विधीयते। न अर्थात मित्वं न भवति। पूर्वोक्तेन केनचित् गणसूत्रेण प्राप्तस्य मित्वस्य अनेन निषेधः क्रियते। अत्र गणसूत्रे ये धातवः उक्ताः कम् अम् चम् एते त्रयोपि अमन्ताः सन्ति। अतः अमन्तत्वात् जनि ज्रीष् क्नशु रञ्जो मन्ताश्च इति गणसूत्रेण मित् संज्ञा प्राप्ता वर्तते। तस्याः प्राप्तायाः मित् संज्ञायाः निषेधो विधीयते अनेन गणसूत्रेण। न कम्यमि च माम् अर्थात कम धातुः अम धातुः चम धातुः एते धातवः अमन्तत्वेपि मितो न भवन्ति। तेन णौ एतेषाम् उपधारस्व न भवति। अतः कम धातोः रूपं भवति कामयते। कम धातोः कमेर्णिङ् इति स्वार्थे णिङि अनुबन्धलोपे कम इ णिङ्हणित्वात् कम इत्यस्य उपधायाः अकारस्य वृद्धौ काम इ सम्मेलने कामि इति ण्यन्तो धातुः। तस्मात् धातोः णिङ्हङित्वात् आत्मने पदे कामयते इति रूपं भवति। साधितम् अस्ति रूपं प्रागेव कम धातोः पूर्वं आगतः अस्ति। कमुकान्तौ कान्तिः इच्छा। कामयते कामयेते कामयन्ते इत्यादि निरूपाणि भवन्ति लटि लकारे। प्रसिद्धम् उदाहरणम् अस्ति, प्रयोगः अस्ति, न त्वहं कामये राज्यं न स्वर्गं न पुनर्भवम्। कामये दुःखतप्तानां प्राणिनाम् आर्तिनाशनम्। वारद्वयं कामये इति पदं प्रयुक्तम् अस्ति। प्रथमे चरणे अपि तृतीये चरणे अपि कामये। ण्यन्तस्य कामी धातोः लटि लकारे उत्तम पुरुषैकवचने प्रयोगः। यदि अमन्तत्वात् धातोः मित् संज्ञा स्यात् तर्हि मितां ह्रस्वः इत्यनेन ह्रस्वापत्तिः स्यात्। ह्रस्वे सति
कमयते इति अनिष्ट रूपापत्तिर्भवेत्। अतः मित्वं निवारितं निषेधितम् अनेन गणसूत्रेण। एवमेव अम धातुः, अम धातुः अपि अमन्तः अस्ति। अमन्तत्वात् जनि ज्रीष् नसुरञ्जो मन्ताश्च इत्यनेन मित्वं प्राप्तम् अस्ति। तस्य निषेधो भवति न कम्यमि च माम् इति गणसूत्रेण। अम धातुः अमगत्यादिषु उक्तः। अमति इत्यादीनि रूपाणि भवन्ति अण्यन्तस्य। तस्मात् प्रेरणायां णिचि अम इ णिचः णित्वात् अम धातोः उपधायाः अकारस्य वृद्धौ आम इ इति भवति। जनि ज्रीस् इति गणसूत्रेण मित्वं प्राप्तं। मित्वे सति ह्रस्वादेशः प्राप्तो भवेत्। तन्निवारणार्थं न कम्यमि च माम् इत्यनेन मित्वस्य निषेधः कृतः। मित्वाभावे न ह्रस्वादेशः, अतः आमि धातोः रूपं भवति आमयति। एवमेव चम धातुः चमु छमु जमु झमु अदने उक्तम् अस्ति। अदनार्थकः चम धातुः वर्तते। तस्मात् णौ णिचः णित्वेन उपधा वृद्धौ चाम इ। अत्रापि जनि ज्रीष् नसुरञ्जो मन्ताश्च इत्यनेन अमन्तत्वात् प्राप्तस्य मित्वस्य अनेन गणसूत्रेण निषेधो विधीयते। मित्वाभावे ह्रस्वादेशो न भवति। अतः चामि इति धातोः चामयति इति रूपं भवति। एवं उदाहरणानि सर्वाणि दत्तानि। कामयते आमयति चामयति इति। अत्रापि ग्रन्थे उदाहरणानि लिखितानि सन्ति। कामयते आमयति चामयति। अग्रे गणसूत्रम् अस्ति शमो दर्शने। अत्रापि गणसूत्रे न कम्यमि च माम् इति सूत्रात् न इति पदम् अनुवर्त्यते। अतः अस्य सूत्रस्य अर्थो भवति दर्शने अर्थे विद्यमानः यः शमधातुः तस्य मित्वं न भवति। अनेनापि मित्वनिषेधः क्रियते। सर्वत्र न अपितु दर्शने अर्थे। अन्येषु अर्थेषु भवति। दर्शन भिन्नाः ये अर्थाः तेषु अर्थेषु भवति। शमो दर्शने इति गणसूत्रं व्याख्यातमस्ति। शाम्यतिर्दर्शने मिन्न स्यात्। शमधातुः एकः दिवादौ पठितः। शमु उपशमे शन विकरणः यस्य शाम्यति इति रूपं भवति। अण्यन्तस्य लटि शाम्यति इति रूपं। किंच अपरः शमधातुः चुरादौ अपि पठितः। चुरादौ यः पठितः स तु मित् नास्ति। नान्ये मितो हेतौ इत्यनेन अहेतौ अर्थात् स्वार्थिके णिचि पंचैव धातवः ज्ञपादयः मितो भवन्ति, अन्ये न भवन्ति। अतः ज्ञपादि पंचक व्यतिरिक्तत्वात् चौरादिकः शमधातुः मित् नास्ति। अतः तस्य मित्व निषेधः अनेन गणसूत्रेण न क्रियते। किंतु दैवादिको यो धातुः शमु उपशमे शन विकरणः तस्य मित्वम् अमन्तत्वात् यत् प्राप्तं जनि ज्रीष् नसुरञ्जो मन्ताश्च इत्यनेन तस्य मित्वस्य अनेन गणसूत्रेण अनेन गणसूत्रेण केन शमो दर्शने इत्यनेन निषेधः क्रियते। केवलं दर्शने अर्थे इति ध्यातव्यम्। शाम्यतिर्दर्शने मित् न स्यात्। उदाहरणं निशामयति रूपं। रूपं निशामयति।
निशामयति इत्यस्य का अर्थः? पश्यति। दर्शने अर्थे वर्तते अत्र निपूर्वक शम धातुः। दर्शने अर्थे अस्ति, अतः अमन्तत्वात् प्राप्तस्य मित्वस्य निषेधो भवति शमो दर्शने इति गणसूत्रेण। मित्वाभावे उपधायाः आकारस्य ह्रस्वो न भवति, अपितु णिचि परे वृद्धौ सत्याम् आकारस्य आकारे जाते शामि इति धातुरूपं भवति। तस्य लटि शामयति इति रूपं, नि इति उपसर्गः, निशामयति इति प्रयोगः। निशामयति अर्थात पश्यति किंवा दर्शयति। इदं तु उदाहरणं जातं। दर्शने इति वचनात् दर्शन भिन्ने अर्थे निषेधो न भवति। अतः यदि दर्शन भिन्नः अर्थः अस्ति तदा तु अमन्तत्वात् शमधातोः भवत्येव मित्वं, मित्वे सति ह्रस्वादेशो भवति। अतः प्रत्युदाहरणम् अस्ति किम्? अन्यत्र तु, अन्यत्र अर्थात दर्शन भिन्ने अर्थे तु उदाहरणम् अस्ति, प्रत्युदाहरणम् अस्ति प्रणयिनो निशमय्य वधूः कथाः। अत्र निशमय्य इति प्रयोगः, लेवन्तोऽयं प्रयोगः। क्त्वः स्थाने लेवादेशो भवति समासे, समासे नये पूर्वे क्त्वो ल्यप। निपूर्वकात् शमधातोः क्त्वा प्रत्ययः अस्ति। क्त्वा प्रत्ययो भवति केन सूत्रेण? सामान्यं यत् सूत्रम् अक्त्वा प्रत्यय विधायकं सूत्रम्। निष्ठा इत्यनेन तु अक्त क्तवतु प्रत्ययो विधीयते। क्त्वा प्रत्यय विधायकं सूत्रम् उच्यताम्। समानकर्तृकयोः पूर्वकाले, पूर्वकालिक क्रियावाचकात् धातोः ये क्रिये समानकर्तृके भवता। समानकर्तृक क्रिया पूर्वकालिक क्रियावाचकात् धातोः किं भवति? अक्त्वा प्रत्ययो भवति। शम धातोः क्त्वा प्रत्यये शमित्वा इति रूपम्, तस्य नि इति उपसर्गेण समासः। अत्र तु णिजन्तस्य प्रयोगः अस्ति। शम धातोः णिचि प्रत्यये प्रेरणायां शम इ णित्वात् उपधायाः अकारस्य वृद्धौ शाम इ शामि इति रूपं जायते। तत्र नि इति उपसर्गः अस्ति। तस्मात् क्त्वा प्रत्यये नि इति उपसर्गेण सह क्त्वान्तस्य समासे कुगति प्रादयः इति सूत्रेण समासे नै पूर्वे क्त्वो ल्यप इति सूत्रेण क्त्वः स्थाने ल्यबादेशो भवति। ल्यपि अनुबंध लोपे य इति अवशिष्यते। नि शामि य। शामि इत्यत्रयः णिः तस्य स्थाने अयादेशो भवति। ल्यपि लघु पूर्वात् इत्यनेन किं भवति? अयादेशो भवति। कदा भविष्यति? यदा पूर्वः लघुः स्यात्। पूर्वः लघुः कथं जायते? मित्वेन ह्रस्वादेशे कृते। अतः अत्र दर्शनम् अर्थो नास्ति, अपितु अत्र श्रवणम् अर्थो विद्यते। दर्शन भिन्नः अर्थः कः? श्रवणम्। श्रावणं वा निशमय्य अर्थात श्रावयित्वा। दर्शन भिन्नस्य अर्थस्य सत्वात् शमो दर्शने इति निषेधः न प्रवर्तते, अपितु अमन्तत्वात् शमधातोः मित्वं भवति। मित् संज्ञायां जातायां मितां ह्रस्वः इति
आकारस्य ह्रस्वः भवति अकारः, ह्रस्वे कृते लघुपूर्वः जातः णिः, तस्य णेः स्थाने ल्यपि लघुपूर्वात् इति अयादेशो भवति। निशमि य णेः अयादेशे नि शमय य सम्मेलने निशमय्य इति रूपं सिद्ध्यति। समासाभावे यदि नि इत्युपसर्गेण सह समासो न स्यात् तर्हि किं रूपं स्यात्? शमयित्वा। तत्रापि भवति मित्वं मित्वात् ह्रस्वः, अर्थः स एव वर्तते, श्रावयित्वा। शमयित्वा इत्यनेन निशब्दस्य समासे क्तो ल्यवादेशे रूपं भवति निशमय्य, तत्र ल्यपि लघुपूर्वात् इति अयादेशो विशेषः। अवगतम्? निशमय्य इति प्रयोगस्य सिद्धिः अवगता? अव्ययं वर्तते। अक्त्वा तो सुन् कसुनः अव्ययसंज्ञकाः भवन्ति, क्त्वा प्रत्ययान्ताः। अयमपि क्त्वा प्रत्ययान्त एव। क्त्वः स्थाने ल्यवादेशः, स्थानिपद्भावेन ल्यपि अपि क्त्वा बुद्धिर्जायते, अतः अव्ययं भवति। तदर्शने इति वचनस्य प्रत्युदाहरणम् इदं निशमय्य बधूः कथाः। बधूः कथाः प्रणयिनः निशमय्य अर्थात श्रावयित्वा। दर्शन भिन्नस्य अर्थस्य सत्वात् अत्र निषेधो न प्रवर्तते, मित्वं भवत्येव। अग्रे पंक्तिरस्ति कथं तर्हि निशामय तदुत्पत्तिं विस्तराद् गदतो मम। सुप्रसिद्धा पंक्तिः भगवत्याः पाठे। अत्र निशामय इत्यस्य अर्थः कः? शृणु। निशामय अर्थात शृणु, तत् श्रवणम् अर्थः अस्ति। श्रवणं दर्शन भिन्नं भवति। दर्शनं चाक्षुषज्ञानं, श्रवणं श्रावणज्ञानं। चाक्षुष भिन्नस्य अर्थस्य सत्वात् यथा निशमय्य बधूः कथाः इत्यत्र मित्वनिषेधो न जातः, तथैव अत्रापि मित्वनिषेधेन न भवितव्यम्, अर्थात मित्संज्ञया भाव्यम्। यदि मित्संज्ञा भवति तर्हि ह्रस्वादेशो भविष्यति। ह्रस्वादेशे कृते केन रूपेण भाव्यं? निशमय इति, किन्तु ग्रन्थे निशामय इति रूपं वर्तते। एतद् रूपं कथं जातम्? अत्र शम्भो दर्शने इति गणसूत्रेण मित्वनिषेधः कथं प्रवृत्तः इति प्रश्नः। अत्र तु निषेधस्य विषयः नास्ति। श्रवणस्य अर्थस्य विद्यमानत्वात् श्रवणं दर्शन भिन्नम्, अतः तत्र अर्थे मित्वनिषेधो न भविष्यति, मित्वं भविष्यति। मित्वे सति ह्रस्वादेशो भविष्यति। तर्हि कः प्रयोगः इष्टः? निशामय इति। निशामय इति प्रयोगः कथम्? अत्र ह्रस्वः कथं न जायते इति प्रश्नः वर्तते। तस्य समाधानं वक्तव्यम्। उक्तं समाधानम् आचार्येण ग्रन्थकृता। किं? शम आलोचने इति चौरादिकस्य। निशामय इति रूपं यद् वर्तते तत् शमु उपशमे इति दैवादिकस्य नास्ति। दैवादिकस्य शमधातोः मित्वं प्राप्तं, तस्य निषेधो वर्तते शमो दर्शने इत्यनेन। चौरादिकस्य शम आलोचने इत्यस्य तु मित्वं नैव भवति, नान्ये मितो हेतौ इत्यनेन निषेधात्। मित्वाभावे तस्य ह्रस्वादेशो न भवति, अतः तस्य शामयति, निशामयति, निशामय इति प्रयोगः निर्विघ्नः संपन्नः।
शम आलोचने इति चौरादिकस्य इदं रूपम्। चौरादिकस्य मित्वं नास्ति। स्मर्यते? नान्ये मितो हेतौ इति निषेधात्। तत्र प्रश्नः क्रियेत यत् चुरादिगणे पठितः शमधास्तुस्तु आलोचनार्थको विद्यते। अत्र तो आलोचनम् अर्थो नास्ति, अस्य तु श्रवणम् अर्थः अस्ति। तर्हि श्रवणे अर्थे कथं चौरादिकस्य ग्रहणं? तत्र उच्यते धातूनाम् अनेकार्थत्वात्। पुनः पुनः स्मार्यते, धातवः अनेकार्थाः भवन्ति, अर्थनिर्देशस्तु उपलक्षणं भवति। अतः चुरादौ आलोचनार्थको यो धातुः पठितः स धातुः श्रवणार्थकोऽपि भवितुम् अर्हत्येव। श्रवणे वृत्ति शाम्यतिवत्। उदाहरणं दृष्टान्तः अस्ति। यथा दिवादिगणे पठितः धातुः उपशमे वर्तते, शमु उपशमे, तस्य दर्शने अर्थे प्रयोगः अस्ति निशामयति रूपम्। तस्य श्रवणे अर्थेपि प्रयोगः अस्ति निशमय्य वधूः कथाः। एते द्वे अपि रूपे निशामयति रूपम् अनिशमय्य कथाः द्वे अपि रूपे कस्य? दैवादिकस्य शमधातोः। शः धातुः कस्मिन् अर्थे पठितः? उपशमे अर्थे पठितः, परन्तु अनयोः प्रयोगयोः उपशमः अर्थः नास्ति। एकत्र दर्शनम् अर्थः अस्ति यत्र मित्वं निषिद्धम्, अपरत्र श्रवणम् अर्थः अस्ति यत्र मित्संज्ञा जायते। तथैव चौरादिकोऽपि धातुः श्रवणार्थकः कथं न भवेत्? भवितुं शक्नोत्येव। तस्यैव रूपम् इदं निशामय इति। शाम्यतिवत्। अग्रे गणसूत्रम् अस्ति यमो परिवेषणे। अत्र पदच्छेदः कार्यः यमः अपरिवेषणे। यमः परिवेषणे यदि एवं विच्छेदः क्रियेत तदा यमो इति रूपं न स्यात्। यमस् इति सकारस्य ऋत्वे उत्वं पकारे परे तु भवितुं नार्हति। उत्वं भवति अतोरोरो प्लतात् इत्यनेन अकारे परे, अथवा हसि च इति हसि परे, पकारस्तु हस् नास्ति। अतः यमः परिवेषणे इति न विच्छेदः, अपितु यमः अपरिवेषणे इति विच्छेदः, खण्डाकारो वर्तते। अतः अस्य सूत्रस्य अर्थो भवति यच्छतिर् भोजनातोऽन्यत्र मिन्न स्यात्। अत्रापि न कम्यमि चमाम इति गणसूत्रात् न इति पदम् अनुवर्तनीयम्। अनेनापि गणसूत्रेण मित्वनिषेधो विधीयते। कस्य मित्वनिषेधो विधीयते? तो यमः अर्थात यमधातुः मित् न भवति। कदा मित् न भवति? तो अपरिवेषणे अर्थे यदा भवति तदा मिन्न भवति। यदा यमधातुः अपरिवेषणे परिवेषण भिन्ने अर्थे भवति तदा अयं धातुः मित् न भवति। अनेन सूत्रेण मित्वं निषिध्यते। परिवेषणं नाम किं? किं नाम परिवेषणं? यदा भोक्ता भोजनार्थम् उपविशति तस्य अग्रे भोजनपात्रं स्थाप्यते तदा भोजयित्रा भोजनपात्रे यानि भोज्य वस्तूनि संनिधाप्यन्ते स्थाप्यन्ते, भोज्य पदार्थाः स्थाप्यन्ते, तत् स्थापनं भवति परिवेषणं। तस्य परिवेषणस्य उद्देश्यं किं? भोक्ता भोजनं, भोक्ता भोजनं करोतु इत्युद्दिश्य इत्याशयेन भोजयित्रा पात्रे भोज्य वस्तूनि
परिवेश्यन्ते। तस्मिन् परिवेशने अर्थे निषेधो नास्ति, अपितु अपरिवेशने, परिवेशन भिन्ने अर्थे मित्वस्य निषेधो भवति। अर्थः अवगतः? यच्छति ही यम धातुः, यम धातोः लटि यच्छति रूपं भवति। इषु गम्यमां छ इत्यनेन धातोः मकारस्य छकारादेशे कृते यच्छति यच्छतः यच्छन्ति इत्यादयः प्रयोगाः भवन्ति। तस्मात् उक्तं यच्छति भोजनातः अन्यत्र, भोजन परिवेषणं, भोजनार्थं यत् वस्तूनि स्थाप्यन्ते, तस्मात् अन्यत्र मिन् न स्यात्, अनेन मित्तु निषेधो भवति। उदाहरणम् आयामयति, आङ् पूर्वकः यम धातुः अस्ति, यम धातुः णिचि यमः अकारस्य उपधायाः वृद्धौ याम इ इति भवति। तत्र यम धातुः अमन्तत्वात् मित्वं प्राप्तं, तस्य मित्वस्य निषेधः यमो परिवेशणे इति गणसूत्रेण विधीयते। यतो हि अत्र आमयति आयामयति इति प्रयोगे परिवेशनम् अर्थः नास्ति, भोजनम् अर्थः नास्ति, तद् भिन्नः अर्थः कश्चन वर्तते। सः अर्थः कः इति जिज्ञासायाम् उच्यते द्राघयति, दीर्घीकरोति, अथवा व्यापारयति, व्यापारे प्रवर्तयति, प्रवर्तयति वा। तद्राघनं व्यापारणं अयम् अर्थः परिवेषण भिन्नः अर्थः। अतः परिवेषण भिन्ने अस्मिन् अर्थे किं भवति, मित्वस्य निषेधो भवति। मित्वाभावात् ह्रस्वादेशो न भवति। अतः यामि इति धातोः यामयति इति रूपम्, आङ् इति उपसर्गः, आयामयति इति प्रयोगः। तस्य अर्थः जायते दीर्घीकरोति अथवा व्यापारयति। परिवेशने तु यदा परिवेशनम् अर्थो भवति तदा तु मित्वं भवत्येव। यथा यमयति ब्राह्मणान्, अत्र यमयति इत्यस्य अर्थः भोजयति, वस्तूनि परिवेश्य भोजनार्थं अनुरुन्धे, अनुरोधं करोति। भोजयति इत्यस्मिन् अर्थे यमयति इत्यत्र णिचि परे यम धातोः मित्वात् वृद्ध्या सम्पन्नस्य आकारस्य मितां ह्रस्वः इत्यनेन ह्रस्वादेशे कृते यमयति इति रूपं जायते। ब्राह्मणान् यमयति अर्थात् भोजयति। पर्यवसितं नियमयन् इत्यादि तु नियमवत् शब्दात् तत्करोतीति णौ बोध्यम्। अस्याः पंक्तेः आशयं स्पष्टीकर्तुं समयः अपेक्ष्यते कश्चन कालः। सः कालः मन्ये इदानीं नास्ति, अतः अत्रैव पाठविरामः क्रियते। अस्याः पंक्तेः व्याख्यानम् अग्रिमे पाठे भविष्यति। ओम शांति शांति शांति।